नमस्कारः। ई पाठशालायाः अस्यां कक्षायां भवतां सर्वेषां ज्योतिष ज्ञान पिपासु छात्राणां अस्यां कक्षायां भवतां सर्वेषां स्वागतं व्याहरामि। अयि भो छात्रा मित्राणि च अद्यतनीय कक्षायाः यः खलु पाठः निर्धारितः वर्तते तस्य पाठस्य विवरणम् एवं रूपेण विद्यते। विषयनाम तत्र ज्योतिषगणितम् षष्ठतमम् इदं पत्रम् आर्षग्रंथ सूर्यसिद्धान्तस्य पूर्वार्धम् षोडशतमः पाठः यस्य विषयः सन्मीलोन्मीलने परिलेखः। अयि भो छात्रा मित्राणि वयं जानीमः यत् कस्यापि पाठस्य संरचनायां कानिचन उद्देश्यानि भवन्ति एव। अतो अस्मात् कारणादेव अस्य पाठस्य निर्माणेपि बहूनि उद्देश्यानि सन्ति। येषां उद्देश्यानां पूर्तिर् अनेन पाठमाध्यमेन भविष्यति। अस्माकं मनसि एषा जिज्ञासा नैसर्गिकी यत् किमर्थम् आचार्यैः अस्य पाठस्य संरचना कृता, किमर्थम् अस्य पाठस्य अध्ययनं वयं कुर्मः, अस्य पाठस्य अध्ययनेन किं भविष्यति, को लाभः भविष्यति, एतेषां सर्वेषाम् उद्देश्यानाम् इदानीम् अहं प्रस्तुतीकरणम् अहं करोमि। तत्र अस्य पाठस्य माध्यमेन सम्मीलनोन्मीलनयोः ज्ञाने छात्राः दक्षतां प्राप्नुवन्ति। वयं सर्वे जानीमः यत् ग्रहणस्य पञ्चावयवाः भवन्ति, तत्र स्पर्शः, सम्मीलनं, मध्यकालः, उन्मीलनं तथा च मोक्षः। एते सर्वे अवयवाः, तेषां विषये ज्ञानम् अनेन पाठमाध्यमेन भवितुं शक्यते, तत्र दक्षतां प्राप्नुवन्ति छात्राः। सहैव ग्रहणस्य स्पर्श मोक्षादि दिग्व्यवस्थायां छात्राः दक्षाः भविष्यन्ति। कस्यां दिशि मोक्षः, कस्यां दिशि स्पर्शः भविष्यति, एतेषां सर्वेषां विषयानां ज्ञानेपि छात्राः दक्षाः भविष्यन्ति। ग्रहणविषयकसंशयानां परिलेखमाध्यमेन निवारणं भविष्यति अनेन पाठमाध्यमेन। अस्य पाठस्य माध्यमेन यः परिलेखनिर्माणम् अस्माभिर्क्रियते, तत्र परिलेखनिर्माणेन अस्य पाठस्य अन्तर्गते ये याः संशयाः आगताः, तेषां संशयानां निवारणमपि अनेन पाठमाध्यमेन भविष्यति। सहैव मध्यग्रहणवशाद् सन्मीलनोन्मीलनयोः प्रक्रियायां सन्दर्भे च छात्राः कुशलाः भविष्यन्ति। अयं च यः खलु पाठः निर्धारितः तस्य पाठस्य विवरणं तत्र ग्रहणस्य स्फुटतया परिज्ञानार्थं छेद्यकविधिना यद् स्फुटीकरणं क्रियते तन्नाम परिलेखः। तत्र सूर्यचन्द्रग्रहणयोः स्पर्श सन्मीलन मध्यम उन्मीलन मोक्षादयः ये अवयवाः सन्ति ते यथार्थरूपेण सिद्धाः न ज्ञायन्ते। अर्थात् यदा कस्यां दिशि ग्रहणारम्भः, कस्यां च ग्रहणमध्यः, तत्र ग्रासमानं किं, कदा उन्मीलनं, कुत्र च मोक्षः इत्यादि समेषां संशयच्छेदनार्थमेव तत्र परिलेखप्रकारः आवश्यको भवति। सर्वेष्वपि ज्योतिषशास्त्रीयग्रन्थेषु अस्य रचनाप्रकाराः समुपस्थापिताः वर्तन्ते। परञ्चात्र सूर्यसिद्धान्तोक्तग्रहणस्य परिलेखविधिरेव प्रस्तूयते। वस्तुतः क्रान्तिवृत्तस्य, चन्द्रविमण्डलस्य, नाडीवृत्तस्य च भिन्नभिन्नधरातले स्थितत्वात् भूपृष्ठे एकस्मिन् अक्षांशे स्पर्शमध्यमोक्षाणां दिग्वैभिन्न्यं संजायते।
अतः प्रत्येकस्मिन् स्थाने ग्रहणस्पर्श मध्य मोक्षादि दिगस्थितिर् भिः उत्पत्तयः तिष्ठन्ति एव। अस्माकं ज्योतिर्विद्भिः तत्र ग्रहबिम्बस्य पूर्वबिन्दुतः उत्तरस्यां दक्षिणस्यां वा कियति प्रदेशे कियान् कालपर्यन्तं च ग्रहणं प्रारप्स्यन्ते, ग्रहणस्य स्थितिकालः कियत्, कदा स्पर्शमोक्षश्च सम्भवेत् इति सर्वमपि निर्धारणं कृतमस्ति। तत्र सूर्यचन्द्रग्रहणयोः स्पर्शकालात् मोक्षकालपर्यन्तं यः कालविशेषः तस्य स्थितिसंज्ञक। पुनः तत्रापि स्पर्शकालात् मध्यग्रहणं यावद् स्पार्शिकं स्थित्यर्थं, मध्यमग्रहणात् मोक्षकालपर्यन्तं च मोक्षिकं स्थित्यर्थं भवति। एवमेव सर्वग्रहणकालज्ञानार्थं सन्मीलनकालात् उन्मीलकालविधाकालावधिकालः विमर्दसंज्ञकः भवति। तत्रापि सन्मीलनकालात् मध्यग्रहणान्तं स्पार्शिकं विमर्दार्थं तथा च मध्यमग्रहणात् उन्मीलनान्तं मौक्षिकं विमर्दार्थं केयम्। तत्र ग्राह्यग्राहककेन्द्रयोः यदा परम अल्पान्तरं भवति तदा ग्रहणं सर्वाधिकम्, अथवा यदा ग्रासमानं परं तदा मध्यमग्रहणात् मध्यग्रहात् पूर्वापरं, ग्रासस्य अपचयदर्शनात् मध्यमग्रहणे ग्राह्यग्राहकयोः केन्द्रान्तरम् अत्यल्पं भवति। अतो सूर्यचन्द्रयोः मध्यग्रहणात् विमर्दार्धनाडिकाहीनेन सम्मीलनकालः स्फुटमध्यग्रहणे विमर्दार्धघटीसहित पर्वान्ते उन्मीलनश्च भवति। यथोक्तम् अस्माकम् आर्षग्रन्थे सूर्यसिद्धान्ते यत् स्फुटतिथ्यावसाने तु मध्यग्रहणमादिशेत् स्थित्यर्धनाडिकाहीने स्पर्शो मोक्षस्तु संयुते, तद्वदेव विमर्दार्धनाडिकाहीनसंयुते निमीलनोन्मीलनाख्ये भवेतां सकलग्रहे। एवमेव तत्र चित्रमाध्यमेन क्षेत्रप्रदर्शनेन च वयं स्पष्टतया ज्ञातुं शक्नुमः यत् कथं तत्र परिलेखनिर्माणविधिः, कः परिलेखनिर्माणविधिः इति। तत्र क्षेत्रप्रदर्शने तत्र क्रान्तिवृत्तं च विमण्डलं च अस्ति। तत्र च इति स्पर्शकाले चन्द्रबिम्बकेन्द्रं भवति, च इति चन्द्रकेन्द्रबिम्बं, ततश्च स्पर्शकालिकः, पुनश्च सन्मीलनकालिकः, च इति चन्द्रबिम्बकेन्द्रं, पुनश्च उन्मीलनकाले चि इति संकेताक्षरेण तत्र चन्द्रबिम्बकेन्द्रं, पुनश्च मोक्षकाले चि इति संकेतेन तत्र मोक्षकालिक चन्द्रकेन्द्रबिम्बं, पुनश्च तत्र चा चि इति सन्मीलनोन्मीलनकाले यत् चन्द्रबिम्बं तस्य केन्द्रमिति, भू इति भूवायाः रवेश्च केन्द्रमिति, पुनश्च भू स्म भू यो इति भूवा व्यासार्धं, ततश्च स्प च वा योचि इति चन्द्र व्यासार्धम्। एवमेव भू च भूसि इति भूवा व्यासार्धधन चन्द्र व्यासार्ध तस्य मानैक्यार्धं भवति। पुनश्च सन्मीलन उन्मीलनकाले विमर्द ज्ञानं कथं स्यात्, तर्हि भू च वा भूचि इति भूव्यासार्ध यत् तद् चन्द्रव्यासार्धहीनं चेत् क्रियते, तदा तथा च चा ल इति चा ल पुनश्च चन्द्रशरः। एवमेव प्रकारेण तत्र भू ल स्वर वा भू ल इति विमर्दार्धकालः कलाः भवन्ति। अत्र यदा चन्द्रबिम्बं चीस्थाने आयाति तदा सम्पूर्णमपि चन्द्रबिम्बं भूभा अन्तर्भूतो भवति। एवमेव यदा
चास्थाने स्ववार चारक्रमात् गच्छति तदा उन्मीलन संज्ञको भवति। अत्र मध्यमग्रहण कालतः सन्मीलनोन्मीलन काले च तुल्यांतरे भवतः। अतो मध्यम ग्रहण वशादेव अत्र सन्मीलनोन्मीलनयोः निर्धारणं कृतमस्ति। अस्य पाठस्य सन्मीलनोन्मीलन परिलेख निर्माण विधिः तत्र आचार्यैः निर्दिष्टः। तत्र परिलेखः नाम किं भवति, अस्माकं मनसि अस्माकं पुरतः एषा शङ्का जायते तस्य तदा कस्यचिदपि वस्तु मूलवस्तुनः प्रतिकृति लेखनम्। अतः तत्र आकाशस्य ग्रहणादीनां प्रतिकृतिः भूमौ फलके वा यल्लिख्यते तदा आकाशे प्रत्यक्षाव लक्ष्यते इत्येव अस्माकं तत्र पाठे। सम्मीलनं नाम किं भवति, तदा यदा सकलमपि ग्राह्यबिम्बं ग्राहकबिम्बान्तर्गतं भवति अहोस्वत् तत्र ग्राह्यग्राहकयोः पश्चिमपाल्योः योगरेव सम्मीलनशब्देन उच्यते। उन्मीलनं नाम तत्र ग्राह्यग्राहकवृत्तयोः पूर्वपाल्योः यदा योगः स्यात् तदा ग्राहकबिम्बस्य ग्राह्यबिम्बेन सार्धम् उन्मीलनं भवति। अतः तत्र विमर्दकालः भवति। तत्र छाद्यछादकबिम्बैक्यार्धे शर्मानं वियोज्य ग्रहणे ग्रासमानं यदि छाद्यबिम्बात् अधिकं तदा सर्वग्रहणं। तस्मिन् सर्वग्रहणे उन्मीलनकालात् सन्मीलनकालात् उन्मीलनकालान्तं कालभेदः एव तत्र विमर्दाख्यो भवति। तत्र शर्मानं कियत् भवति, शरः नाम किं भवति। पूर्णिमान्तकाले सूर्यचन्द्रौ सर्वांशैस्तुल्यौ भवतः तदा एकस्मिन्नेव व्याससूत्रे उभयोः प्रान्तयोः रविः क्रान्तिवृत्ते चन्द्रश्च स्वविमण्डले तिष्ठति। एतयोः रविचन्द्रयोः कदम्बप्रोतवृत्ते यदन्तरं तदेव शरो भवति। शरः नाम यः स्पष्टः कृतः। इदानीं वृत्तचित्रमाध्यमेन ग्रहणस्य ये पञ्चावयवाः भवन्ति तेषां प्रदर्शनं मया अत्र क्रियते। तत्र पु इति सङ्केताक्षरेण पूर्वदिक्, प इति पश्चिमदिक्, उ इति उत्तरदिक्, द इति दक्षिणदिक्, तथा च यथा वयं सर्वे जानीमः यत् सूर्यः क्रान्तिवृत्ते भवति। आचार्यैः प्रतिपादितं यत् सूर्यः कदापि क्रान्तिवृत्तं न जहाति। चन्द्रश्च यत्र भ्रमति तत् चन्द्रविमण्डलं संज्ञकं भवति। अतो तत्र रविचन्द्रबिम्बयोः मानैक्यार्धेन निर्मितं वृत्तं मानैक्यार्धवृत्तं भवति। बलनेन च निर्मितं वृत्तं बलनाश्रितवृत्तं, तथा च भूभा व्यासार्धेन निर्मितं वृत्तं भूभावृत्तं भवति। तथा च रविचन्द्रबिम्बयोः मानान्तरेण निर्मितं वृत्तं मानान्तरवृत्तं भवति। एवमेव तत्र ग्रहणस्य ये पञ्चावयवाः भवन्ति तेषामपि परिलेखद्वारा अत्र चित्रेस्मिन् मया प्रदर्शनं क्रियते। तत्र स्पर्शकालिकाः, पुनश्च तत्र सन्मीलनकालः, मध्यमकालः, पुनश्च उन्मीलनकालः, पुनश्च मोक्षकालः। एवं प्रकारेण तत्र यदा चन्द्रविमण्डले पूर्वाभिमुखगच्छन् चन्द्रः मानान्तरार्धवृत्तान्तरशतो भवति, मानान्तरान्तरागतो भवति, तदा सन्मीलनं। यदा च मध्यग्रहणानन्तरं मानान्तरार्धवृत्तस्य बहिः अर्थात् पूर्वपाल्या सः स्पर्शं करोति तदा सन्मीलनं भवति। अस्मिन् विषये अस्माकं शास्त्रकारैः उन्मीलनं यद्भवति अत्र सन्मीलनम् उन्मीलनं च कथं स्यात् आचार्यैः प्रतिपादितं। तत्र मानान्तरार्धेन मितां शलाकां ग्रासदिग्मुखीं निमीलनाख्यां
तद्यात् तन्मार्गे यत्र संस्पृशेत् ततो ग्राहक खंडेन प्रागवद् मंडल मालिकेत् तद्ग्राह्य मंडल युतिर्यत्र तत्र निमीलनम् एवं मुन्मीलने मोक्ष दिङ्मुखी संप्रसारयेत् विलिखयेत् मंडलम् प्रागवद् उन्मीलनम् मोक्त यथोक्तवत् एवं प्रकारेण तत्र ग्रहणस्य स्फुटतया ज्ञानार्थं ग्रन्थेस्मिन् सर्वादौ स्फुटवलनात् उपयुक्तं तत्र वलनवृत्तस्य निर्माणं कृतं ततो ग्राह्यग्राहकयोगार्थ सम्मितेन व्यासार्धेन द्वितीयं माणिक्यार्धवृत्तं विरच्येत तस्मादेव ग्रहणे सन्मीलनोन्मीलनयोः केन्द्रज्ञानपूर्वकं ग्रहणपरिलेखो विहितः एवं प्रकारेण तत्र ग्राह्यवृत्तकेन्द्रात् मानान्तरार्धेन ग्राह्यग्राहकयोः यद् मानान्तरं तदर्धेन मितां अर्थात् तुल्यां शलाकां सरलरेखां निमीलनाख्याम् अर्थात् निमीलनसंज्ञकां भवति तत्र ग्रासदिग्मुखीं ग्रासस्य स्पर्शस्य वा दिग् तद्दिग अभिमुखीं दद्यात् एवं प्रकारेण सा निमीलन शलाका अर्थात् सरलरेखा वा तन्मार्गे ग्राहकमार्गे यत्र यस्मिन् स्थाने परस्परं संस्पृशेत् तत्र ग्राहककेन्द्रं स्यात् ततो ग्राहकखण्डेन प्रागवद् मण्डलं ग्राहकवृत्तं लिखेत् तद् वृत्तस्य ग्राहमण्डलेन सह यत्र युक्तिः भवति तत्रैव ग्राहकयोः पश्चिमपाल्योः योगः निमीलनं भवति सन्मीलनाख्यो भवति एवमेव वैपरीत्येन उन्मीलने उन्मीलनकालिकपरिलेखं तां मानान्तरार्धमितां शलाकां मोक्षदिग्मुखीं सम्प्रसारयेत् यस्यां दिशि मोक्षो भवति तद् अभिमुखीं समप्रसारयेत् एवं प्रकारेण सा शलाका ग्राहकमार्गे यत्र संलगति तत्र ग्राहककेन्द्रं स्यात् ततो ग्राहकार्धेन ग्राहकवृत्तं विलिखेत् तद् तदवृत्तं ग्राह्यवृत्तेन सह यत्र संयोगः करोति तत्र पूर्ववद् उन्मीलन यथोक्तवत् ग्राह्यग्राहकपूर्वपाल्योः योगो भवति इति ज्ञातव्यम् अत्र कः उपपत्तिः का उपपत्तिः अस्य अत्र आचार्यैः स्पष्टतया सर्वं लिखितं वर्तते यत् वस्तुतः सम्मीलनकालात् उन्मीलनकालपर्यन्तं सर्वग्रहणकाले ग्राहकबिम्बो ग्राह्यबिम्बं विशेषेण मर्दयति अतः सम्मीलनकालात् उन्मीलनकालपर्यन्तं विमर्दकाल इति कथ्यते अतः सर्वग्रहणे खग्रासग्रहणे चैव सन्मीलनोन्मीलनयोः सम्भवः खण्डग्रासग्रहणे च तयोः अभावत्वात् स्पर्शमध्यमोक्ष एते मध्यमोक्षः उपास्तिस्र एव स्थितयो भवन्ति सूर्यग्रहणे यदि ग्राह्यसूर्यबिम्बकलामानं ग्राहकचन्द्रबिम्बकलामानात् अधिकं स्याद् तर्हि स्पर्शात् अनन्तरं ग्राह्यग्राहकयोस्तदा मध्यग्रहणात् प्रागन्तः स्पर्शः मध्यग्रहणात् पश्चात् अन्तः स्पर्शश्च यद्भवति ततः अश्वलोहोपखुराम कृतित्वात् तत्र अश्वलोहोपखुराभसंज्ञकः कथितः अत्रोक्तेषु श्लोकेषु सम्मीलनोन्मीलनयोः परिलेखक्रमः प्रदर्शितः वस्तुतः यदा ग्राह्यग्राहकवृत्तयोः पश्चिमपाल्योः योगः स्यात् तदा सकलमपि ग्रहबिम्बं ग्राहकवृत्तान्तर्गतं भवति तदा सन्मीलनम् एवम् उन्मीलने ग्राह्यग्राहकवृत्तयोः पूर्वपाल्योर्योगो भवतीति अतः सन्मीलनोन्मीलनयोः ग्राह्यग्राहकवृत्तयोः केन्द्रान्तरं मानार्धान्तरसमं तेन ग्राह्यवृत्तकेन्द्रात् स्पर्शदिगभिमुखं मानार्धान्तरसूत्रं
ग्राहक मार्गे यत्र लग्नम स्यात् तत्र ग्राहक केन्द्रम स्यादेव। अतः तस्मात् केन्द्राद् ग्राहक मानार्धोत्पन्नम वृत्तम ग्राह्य वृत्तेन सह यत्र स्पर्शं करोति तत्र सम्मीलनम्। पुनश्च यत्र यस्मिन् स्थाने मोक्षदिशि मानार्धांतर सूत्रम ग्राहक मार्गे लगति तस्मात् स्थानात् ग्राहक अर्धोत्पन्नम वृत्तम ग्राह्य वृत्ते यत्र संलगति तत्र उन्मीलनम् भवेदेव। एवं अत्र उदाहरण माध्यमेन क्षेत्र प्रदर्शनेन च स्पष्टं भवति यद् तत्र के इति ग्राह्य बिंबकेन्द्रम्, पुनश्च के उ स इति ग्राह्य बिंबम्, पुनश्च श उ द इति उत्तर दक्षिण बिंदौ, तथा च श ग्र ग्रस्वर स स्वर च ग्राहक बिंब मार्गः, श उ श स्वर द इति मानैक्यार्ध वृत्तम्, एवञ्च ग्र इति सम्मीलन वृत्तकेन्द्रम्, ग्र पुनश्च इति उन्मीलन वृत्तकेन्द्रम्। एवमत्र के ग्राह्य केन्द्रात् के ग्र इति मानार्ध स्पर्श दिशि दत्तम्, एवमेव के अर्थात् ग्राह्य बिंब केन्द्रात् मोक्ष दिशि ग्र दत्तम्, यद् ग्राह्य बिंब केन्द्रात् मिथः तुल्यांतरौ भवतः। अत्र ग्र सम्मीलन ग्राहक वृत्तकेन्द्रम्, अतः तस्मात् ग्राहक वृत्तकेन्द्रात् नवत्यंशेर विधीयमानं वृत्तं सम्मीलन ग्राहक वृत्तं भवति। तदवृत्तं ग्राह्य बिंबेन सार्धं संबिंदौ संलगति। एतस्मादेव यत्र अर्थात् यस्मिन् स्थाने सम स्थाने तद ग्राहक सम्मीलन वृत्तस्य संयोगो भवति तत्रैव सम्मीलन स्थानम्। एवञ्च ग्रस्वर मोक्षदिशि उन्मीलन ग्राहक वृत्तकेन्द्रं वर्तते। अतो ग्रस्थानात् पुनश्च तत्र नवत्यंशैर विधीयमानं वृत्तं उन्मीलन वृत्तं संजायते। एवं अस्मात् उन्मीलन वृत्तस्य यत्र यस्मिन् स्थाने ग्राह्य बिंबेन सार्धं स्पर्शं भवति तद निमीलन स्थानं भवति। तत्र सूर्यग्रहणे सूर्यबिंबापेक्षया तद ग्राहकस्य चंद्रबिंबस्य अल्पत्वाद् सूर्यस्य सर्वग्रहणं सर्वदा न भवत्येव। कदाचित् सूर्यबिंबमानं परम अल्पं चंद्रबिंबमानं च परमाधिकं भवति, तदानीमेव सर्वग्रहण संभवः स्यात्। एवं प्रकारेण सूर्यग्रहणे ग्राह्यबिंबात् ग्राहकबिंबस्य अल्पत्वाद् ग्राह्य ग्राहकयोः केन्द्रांतरे शून्य समे यदा स्याद् तदा क्रांतिविमण्डलयोः समपातस्थाने रविचंद्रबिंबयोः केन्द्रत्वात् सूर्यस्य वलयग्रहणं भवितुम् अर्हति। अत्र अवान्तरः यः भेदः तस्य सः भेदः अत्र प्रस्तूयते। तत्र वस्तुतः स्पर्शात् मोक्षकालपर्यन्तं विमण्डलस्य वलनस्य चन्द्रशरस्य च प्रतिक्षणमेव वैलक्षण्यम्। अतः अभीष्टकाले परिलेखमाध्यमेन ग्राह्यग्राहकयोः अन्तरम् अवाप्यते। भास्कराचार्येण सिद्धान्तशिरोमणौ तत्र ग्रहणपरिलेखस्य यः विधिः निर्धारितः सो अत्र प्रस्तूयते। तेन प्रतिपादितं यद् एकस्मादेव केन्द्रात् समीकृतायां भूमौ ग्राह्यबिम्बव्यासार्धेन एकं वृत्तं पुनश्च ग्राह्यग्राहकबिम्बव्यासार्धेन च द्वितीयम् एकं वृत्तं विधेयम्। एवमेव तस्मिन् बिन्दौ दिक्साधनं कृत्वा पूर्वापर याम्योत्तरा च रेखा कार्या। तत्र मानैक्यार्धवृत्ते चन्द्रस्य वलनं स्पर्शस्य पूर्वचिह्नात् मोक्षस्य च पश्चिमचिह्नात् यावत् देयम्। तत्रापि इदम् अवधेयं यद् यदि वलनं याम्यं तदा सव्यक्रमेण अर्थात् प्राचीचिह्नात् दक्षिणपर्यन्तं दक्षिणात् पश्चिमं
पश्चिमाच्च उत्तरम उत्तराच्च पूर्वम देयम्। तत्र ग्राह्य वृत्त केन्द्रात् वलनाग्रगतां रेखां कृत्वा स्पर्शवलनाग्रात् स्पर्शकालिकस्य मोक्षवलनाग्राच्च मोक्षकालिकशरस्य दानं यथा दिशं यावदेव देयम्। मध्यमशरस्य दानं केन्द्रात् वलनसूत्रे दातव्यम्। शराग्रचिह्नात् ग्राहकबिम्बव्यासार्थेन वृत्ते कृते स्पर्शस्य मध्यमस्य मोक्षस्य सम्मीलनोन्मीलनयोः ज्ञानं च भवति। अत्र आचार्येण सम्मीलन उन्मीलनकाले इष्टग्रासस्य ज्ञानं विधाय सम्मीलनोन्मीलनयोः परिलेखप्रकारः प्रदर्शितः। तत्र आदौ आचार्येण ग्राहकमार्गस्य निर्धारणं कृतं, तद्यथा स्पर्श शराग्राद् मध्यशराग्रता रेखा सह प्रग्रहमार्गो देयः। एवमेव तत्र मध्यमशराग्रान् मुक्तिशर अग्रता रेखा अन्या रेखा या कार्या, एवमेव तत्र सह मुक्तिमार्गः ज्ञातव्यः। तदा बिम्बान्तरार्धप्रमाणेन केन्द्रस्थानात् एकं वृत्तम् उत्थाय तस्य वृत्तस्य मार्गद्वयेन यत्र यौ योगौ स्यात् तस्मात् योगद्वयचिह्नात् भूभार्धतुल्यसूत्रेण वृत्तं निर्माय सन्मीलनोन्मीलने ज्ञातव्ये। सन्मीलनकाले ग्राह्यग्राहकबिम्बयोः केन्द्रान्तरं मानान्तरार्धतुल्यं कर्णरूपं भवति। अतः ग्राह्यकेन्द्रात् कृतं यः कर्णं कृतं तत्र स्पार्शिकग्रहमार्गे यत्र लगति तत्र ग्राहककेन्द्रं भवति। एवं प्रकारेण तत्र ग्राहकवृत्तं ग्राह्यमण्डलं यत्र स्पृशति तत्र सम्मीलनस्थानम्। पूर्ववदेव तत्र उन्मीलनेऽपि ग्राह्यग्राहकबिम्बयोः केन्द्रान्तरं मानान्तरार्धतुल्यं करणरूपं भवति। अत्र सन्मीलनोत्पत्तिः तत्र उन्मीलनात् भिन्नमेव, यतोहि मोक्षस्य भिन्नदिग्वतात् तत्र सन्मीलनोपपत्तिः उन्मीलनवशात् तत्र अभिन्नमेव भवति, यतोहि तत्र मोक्षस्य भिन्नदिक्त्वात् सम्मीलनात् उन्मीलनं भिन्नदिशि एव भवति। यथोक्तं ये स्पर्शमुक्त्योर्विशिखाग्रचिह्नं ताभ्यां पृथग् मध्यशराग्रयाते रेखे किल प्रग्रहमोक्षमार्गौ तयोश्च माने विगण्य वेद्ये। बिम्बान्तरार्धेन विधाय वृत्तं केन्द्र अथ तन्मार्गयुतिद्वयेऽपि भूभार्धसूत्रेण विधाय वृत्ते सम्मीलनोन्मीलनके च वेद्ये। एवं प्रकारेण तत्र सर्वं स्पष्टं कृतम् आचार्यैः। सारांशरूपेण वयं वक्तुं शक्नुमः यत् ग्रहणस्य स्फुटज्ञानार्थं परिलेखस्य अत्यावश्यकता भवति। तत्र ग्रहणपरिलेखनार्थं वलनवृत्त विमण्डलवृत्त शर दिग्ज्ञानं च भवितव्यम्। एवञ्च दिग्गणितैक्यतायाः सम्पादनार्थम् एवं गणितीयप्रतीतिसम्भवनार्थं च परिलेखस्य महद् उपयोगो भवति। मध्यग्रहणवशादेव आचार्येण सन्मीलनोन्मीलनयोः साधनं कृतं। सहैव यदा ग्रासमानं ग्राह्यबिम्बाद् अधिकं स्यात् तदा सकलं ग्राह्यबिम्बं ग्राहकबिम्बान्तर्गतं भवति। इत्येव सर्वं तत्र अस्मिन् पाठे, यः पाठः निर्धारितः तत्र सर्वं मया वर्णितम् इत्येव उक्त्वा अहं विरमामि। धन्यवादः।